मार्कण्डेयवाच सावर्णी सूर्यतनयो यो मनोगतिदेशमः निशामे तदुत्पत्तिं स्तराद्विदतो मम महामायानुभावेन धामन्मन्दिराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वरुचिरुशुम्भः श्रुतो नाम राजा भूसमस्ते चितमण्डले तस्य बाल्यतः सम्यक् प्रजा पुत्राणि ववसं बहुशत्रौ भूपा कोला वितस्रस्ता तस्य तैर्वद्युद्धा न्यौनिरपिसत युद्धे गोला विध्वंसविजितः तथा सुपरमायातो निशिदेशादिबोधत् आक्रान्तसमा भागैस्तैः सदा प्रबलारिभिः आमातैर्बलिवरदृष्टैर्प्रबलस्य दुराद्भिः कोशोबलमचाभृतं तत्रापि स्वभृतः ततो मृगया व्याजेन तस्वाम्य स भूपति एकाख्ययमारुजगामगहनं स तत्राशमन्द्राचितिजवरिस्वीरस प्रशान्ताश्वापदा किरणं मनुष्यशोभशोभितं तस्तौ किञ्चित्कालं च वृणादेन सत्कृता तस्मिन् मुनिवरश्रमे सोचिन्त्यन्ता तत्र मत्ता कृषिचेतनः मत्पूर्वै पालितं पूर्वं मया हीनं पुरमिदत् मद्वृत्तैस्तैर्सद्वृत्तै धर्मतः फलदीन वा न जाने स्वप्रधानो मे शूरस्तदामद मम वैर्यवशं यादाकानभोगानुलप्सते एवानुगदानि तम्प्रजाधनभोजनैः अनुवृत्तिं ध्रुवं तीर्थ कुर्वन्त्यं न्यूमहिवृताम् असम्यक् वशीलैस्ते कुर्वति सततं व्ययाम् सञ्चितासोति दुःखेन क्षयं घोषो गमिष्यति एतच्चान्यसतं चिन्तयामास पार्थिव तद्दिर्प्राशमाभ्यास वैषमिकं तदसं स वृक्षस्तेनेकस्त्वं भूतिशाग्मैत्रकः स शोकैव कस्मात् तं दुर्मणाय व्रजते इत्याक्रमशस्तस्य भवते प्रणियोदितं प्रत्युवचितं वैश्य प्रश्रयवनतोणिमं वैश्युवाच समाधिर्नाम वैश्यमुत्पन्नो धृणां कुले पुत्रधारिणस्तस्तदनुपादसाध्वी विहीन च धनिर्धारी पुत्रैरादाय मेदं वनवागतो दुःखे निरस्तश्चाब्दबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मकां प्रवृत्तिं सुजनानां च धारणं जातसंस्था किं निदिशां नेक्षेमोक्षेमं किं कथं ते किं सद्वृद्धा विवृद्धा किं नो सुतः राजोवाच ये निरस्तो भवान् लुब्धे पुत्रधारधिप्रधनैः तेषु किं भवतः स्नेहमनुबन्धादिमानसं वैश्योवाच एवमेतदा भवान् मद्गतं वचः किं करोमि पत्नाद्यं मम निष्णां मनः स्नेहं धनलब्धैराकृतः पतिजनः अर्धं च हादितेष्वेव मे मनः किमिदन्नाभिजानामि जानामि महामते यत् प्रेम प्रबलं न चित्तं विनेशबन्धसु तेषां कृते मे विश्वासो द्रवणसमजायते करोमि किमेन मनतेषु वृत्तिषु निश्रं मार्कण्डेय उवाच ततस्तौ सहितो विप्रतं मुनिं समुपस्थौ समाधिनां वेषु स्वस्य च पार्थिवसत्तमः कृततो यथा न्यायदानं तेन समेतम् उपविष्टौ कदा काचित् पार्थिवौ राजोवाच भगवतामहं द्रष्टुमिच्छामि किमतः दुःखाय मे मनसा चिन्तायतामिना मम त्वं गत राज्यस्य राजाङ्गे शूलशभि जानतु पिताख्यस्य मित्रमणिसतमः अयं जनकतः पुत्रे धारे दोषितः स्वजने सन्तक्ततेषु हतिते तथापिति एवं चत्वाभिमतुगितो दृष्टदोषविषयमतविषमानसो तत्किमितन्महाभाग जन्मो ज्ञानोऽपि वासजवत्येष विवेकनस्मूर्धः ऋषिरुवाच नमस्ते समस्तस्य सुन्दरविषयगोचरे विषय च महाभाग याति चैवं पृथक् पृथक् दिवान्ताप्राणिनः केचिकेतन्तव्यापरे केचिदिवद्धारत पठन्तुलदृश्य ज्ञानयो मनुजा सत्य किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं यतनं मनुष्याणां यत्तेषामेव भक्षणां मनुष्याणां च यत्तेषां धूलिमणधूपयोः ज्ञानविशदविच्छेदां पदङ्गाञ्चापचनिषु खनमोजातदान्मोहाद्वीर्यमाणवीक्षुता मानुषामनजव्याघ्रसाभिलाषतां लोभद्वदेवकारान्वितां किर्वशसि तथापि मम तावते मोहगतिनिबन्ध महामाया प्रभावेण संसारस्य कारणं तन्नत्र विस्मयः कार्य योगिनः जगपतेः महामाया हरिशेष तया सम्मते जगत् कर्णविजेतांसि देवी सा फलादक्षमोहाय महामाया भजति तया वसन्ते विश्वं जगदेव चराचरं सैषाप्सन्नावरदारुणां भवति मुक्तये सा विद्या परमा मुक्तिः हेतुभूता सनातनी संसारमन्द हेतु च सैव सर्वेश्वरेश्वरी राजोवाच भगवान् काय सा देवी महामाया भवान्। ब्रवीति गतमदवन्ना सकर्मस्य गन्धज यद्प्रभावाच सा देवीस्वरूपतत्त्वा तत्सर्वमिच्छामि तत्त्वब्रह्मिताम्बलम्। ऋषिरुवाच नित्ये च जगन्मूर्तितया सर्वमिदं तदा ते समर्पतिर्भवता श्वेतां मम देवानां सिद्ध्यर्थमानिरति सा यदा उत्पन्नता लोके सा नित्यमविद्यते योगितामदा विश्वजगते कारणमीकृते आस्ते शेषमजतकल्पान्ते भगवान् प्रभु तदा द्वावसरो घोरविज्ञानमुदकैटवं विष्णुगणवलोद्भूतवन्तं ब्रह्माणमुदितो सनाभिकमले विष्णुतो ब्रह्मा प्रजापतिः दृष्ट्वा तावसरोचोग्रं सुप्तं जनार्दनं तुष्टावधे योगिनिन्द्रं तामेकाग्रता योधनार्थ जगद्धात्रीं योधनार्थ हरे हरे नेत्रखिलायां विश्वेशं जगद्धात्रीं नेत्रां भगवतीं विष्णुतलां देशप्रभु ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं विष्टकार सुरात्मिका सुधा त्वम् अक्षरे नित्य मात्रात्मिका सदा अर्धमात्रा सदा नित्यं त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयितधारदेव विष्णु त्वयितर्जिते जगत् त्वयितबालदेवी त्वं संसर्वदा श्रीष्णु श्रीरूपादं सिद्धिरूपाच भावने दासनिधिरूपा देवदर्शकन्मय महाविद्या महामाया महामेधात्मक्ति महास्मृति महावाचवती महादेवी महाश्री सर्वसुगुणत्रयी भाविनी कालरात्रि महारात्रि मोहरात्रि सदारुणा त्वं श्री त्वमीश्वरी त्वं ह्रीं त्वं बुद्धिर्बोधगजना लज्जाभूषिता दुष्टं घोराकथिनी च विनदा शङ्किनी चापणी बाणभूषिणी परिघायिता सौम्य सौम्य सौम्यतरा श्री सौम्यवती सुन्दरी परापरा परमा त्वमेव परमेश्वरी या जगन्निर्गुजवस्तु सदसदवाखिलात्मिके तस्य सर्वश्रया शक्ति सा त्वं स्मृसेतना या त्वया जगत्स्रष्टा जगद्वाद्यति यो जगत् सोऽभिनिद्रावशं नीतकस्तोतो कस्त्वं स्तुतिमेश्वर विष्णुशरीरगणममीशानि एव च कालिदास्य दुर्दस्तं कस्तोतुं शक्तिमान् भवेत् सा त्वमतं प्रभावे स्वैर्विदाय संस्था मोहितुदरादसमसरोपनुकैर्व प्रबोधं जगत्स्वामिनी यदा मम चितो लघु गोवदजक्रियतामसन्तमेतमासरो ऋषिरुवाच एवं सदा देवी तामसि तद्रवेण सा विष्णुप्रबोधनादाय त्वमनुकैर्व नेत्रान्तकासिका भवति एवमेष संपन्नगुणसुतास्य दिव्यस्तु भूयशृणुमदामिति ऐं ॐ सदृशमार्गणे प्रणदावणिगमनदेवात्मे मधुकेटगुणमोक्षणमृतमोऽस्तु श्रीदुर्गागुणमस्तु विनियोगामाचमदमचरित्रस्य विष्णुऋषे महालक्ष्मी देवता उष्णछन्दा शाकम्भरी शक्ति दुर्गा बीजमजतं यजुर्वेद सर्वशमास्मृतं चरित्रपे विनियोग ध्यानम् ॐ राक्षसकरशृङ्गदेशु कुलिशा पद्मं धनुष्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददति हस्तै प्रसन्नाननां सेवे सैर्भमर्दने मे महा लक्ष्मीं सरोजस्थितां। ॐ ह्रीं ऋषिरुवाच देवासुरममोद्युद्धं पूर्णमोसुतं पुरा महिषासुराणामधिपे देवानां च वृन्दे तत्रासुरमहावीरदेवसेन पराजितं जित्वा सकलान् देवानिन्द्रवन् महिषासुरः तदा पराजिता देवा पद्मयोनि प्रजापतिं पुरस्कृत्य गतासुरत्रे यदा वृद्धं जतं महिषासुरचेष्टं कृतशक्त्यामासु देवाय व्यवस्थितं सूर्येन्द्राग्निवेन्दूनां वयमसुवर्णस्य च अन्येषां चाधिकारं स स्वामी वादि तिष्ठति स्वर्गानिराकृता सर्वे तेन देवगणा भवे विचरन्ति मर्दा महिषं दुरात्मना एतद्वगतं सममुरारिभिजिष्णं शरणमवर्णास्मो वदतचिन्तताम् इदं शम्य देवानुजान् स्मृतिसूदना चकार कोपं शम्भुष भृगुडी कुटिलाग्नौ ततोऽधिकोपपुण्यस्य गुणमदना तथा निश्चक्रामत्तेजो ब्रह्मणशङ्करस्य अन्येषां चैव देवानां शङ्करादीनां शरीरता निर्गतं सुमहं तेजो तच्चक्यं समगच्छत अधिवते च गूढं ज्वलन्तं पर्वतं ददृशुस्ते सुरासत्र ज्वालयतिगन्धरम् अतुलं तत्र ततेज देवशरीरजम् एकस्तत्र व्याप्तरोगादृश यद्वच्चामं तेजस्तेन जातमुखं यामेन चाभनकेश भावश्रुते स स्वामिस्तन योजिकं व्रतं चैतं चाभवत् वरुणजं गौरतमस्तेज भवत् ब्रह्मणस्ते सापादुन्मूल्योक्तेज वसूनां च। अङ्गुले गोपेण च नासिका तस्य सन्ता भूसम्भूता प्रजापतिर्देश निर्नृते अञ्जके तथा भावदेश तेजस्सभ्यमनसः च अन्येषां च देवानां सम्भवतेषां शिवः सदा समस्त देवानां तेजराजि समद्भां रामविलोक्य मुदं प्रापुरमय महेशार्थितः शूलं च शूलं शूलात् निष्कृष्य ततो तस्य विनादिश्चक्रं दत्तवान् कृष्ण समद्वदशकृत शङ्खं च वरुणा शक्तिं ततो तस्य उदासना मारुतवान् चापं बाणमृतिसुधि वशमदसमुत्पादकुलिशादमराधिप गतो तिसराश घण्टामहीरामदार्गतः यथा कालदण्डा दमो दण्डं पाशं जामपतिर्दतौ प्रजापतिशाकमालं वदतो ब्रह्माकमुण्डलं समस्तरोम गोपेषु निजरश्मिदिवाकरः कालस्य दत्तवान् खड्गं तस्य चर्म च निर्मलम् क्षीरोदश्यामलं हारमजरिताम्बरे चूडामणिं दिव्यं कुण्डले खड्गानि च आदजनन्दा शुभ्रं केयूरं सर्पावशो नूपूरं विमलं तद्वदन्तकैवेकमनतमम् अङ्गुलीरत्नानि समस्ता सुमूलीषु च विश्वकर्मा ददौ तस्यै हर्षं जातनिर्मलम् अस्त्राण्यैकरूपनिदापेतं च दर्शनम् अम्लानपङ्कजामालं शिरसु चाभरणम् आददजलतस्य पुंगजं जातिशोभनं हिमान्वानसिंहरत्नानि विविधानि च तदाशून्यं सूर्यापानपादनादिव शेषश्रवणाकेशं महामणिविभूषितं नागानन्दस्य दते पृथिवीमां अन्यैर्विसृण देवी भूषणैर्वदता सम्मानिता सनादोजे चाक्षः संहुर्मो तस्यानादेन घोरेण कृत्स्नमापूरितं नमः अमायतादि महता प्रतिशब्दो महानुभूत् चक्षु सकला लोका समुद्राश गम्भीरे चचालवसुधा चेलो सकला च महीन्द्रा जयति देवा च मदातामोजो सिंहवाहिने तुष्टपुर्मणय चैना भक्तिनम्रातमूर्ध्या दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमरार्य सन्नता किल सन्न्यासे समुद्धस्तुर्दायुधा हाकिमिततिक्रोधादाभाष्यमहिषासुर अभेदावतं शब्दमशेषैर्सुरैर्वदः सततस्ततो देवी अम्नलोकत्रयं बाधाक्रान्त्याय किरीटोल्लाकिताम्बरं शोभिताशेषपातालां धनुर्जानेश्वरेण तां दिशो भुजसत्रेण समन्तायावसन्तां ततः प्रवृत्ते युद्धं तया देव्या सदृशं शस्त्रास्त्रैर्बहुधा मुक्तिरादेव्यधिगन्धरम् महिषासुरसेनानि शिशुराज्ञमासुरा युयुधेशामरजानि चतुरङ्गबलान्वितार्थनामृतैर्भिर्दर्गाज्ञमासुरः आयुधानां च सहस्रेण मानो आयुधानां च सहस्रेण मानो पञ्चाशद्विशद्युतैरशिलोहमासुरः आयुधानां श्रुतैः षड्भिर्भास्करयुधैरणैर्परिवारितः वृद्धव्रतानां कोट्य च युद्धे तस्मिन् विचारकृतानां च पञ्चाशद्भिर्दायुधैः युधे संयततानां परिवारितः चित्रक्षोरतनागिर्विदः युधो संगे दिव्यासहस्रमासुरा कोटिकोटिसहस्रैर्रथानां नदीनां हयानां च युद्धे तत्र महिषासुरः तोमरैर्वन्देबालैश्च शक्तिभिर्मुद्रितः युधो संगे दिव्या खड्गैः परशुपण्डितैः केचित् कैचित् पाषान्दापरे देवीं गणप्रहारे तु देवतामन्तपजग्नो सापे देवतस्थानि शस्त्राणि अत्राणि चण्डिका लीलीवृषिच्छेद निरस्रासवर्षिणी रायतरणा देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राणि चेश्वरि सोऽपि क्रुद्धो धुतसटो देव्यवाहनकेसरी चचारासुरसैन्येषु विश्वासमुजया च युज्यमाना रणीमिका तैव सन्ध्या असम्भूता गणाशद् सहस्रशः युधे परशुभिर्विन्दिपालासि पटिषि नाशयन्तो सुरगणा देवी शक्तिवृणदाः अपाद्यन्तपणहान् गणाशङ्का सदा परे मृदङ्गा च तदैवाने तस्मिन् युधमहोत्सवे ततो देवी त्रिशूलेन गतया शक्तिवृष्टिभिः खड्गादिभिः महासुरान् बाधयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भूमिपाशेन बद्ध्वा चान्यान् कर्षत् केचित् खड्गपाणैर्तदा विबोधिता निपातेन गदया भविष्यते विमुच्य केचिदुदरं मुसलेन वृषम्भदाः केचिन्मदिता भूमौ न भिन्ना शूलेन वचसि निरन्तरः सरोगेन कृता केचनाचरे सेनानुकारिणः प्राणान् मुमुक्षुदृशादना केशादित्वा वच्छिन्ना छिन्नग्रीवादापरे श्रीरामश्रीपतिरन्येषां मन्यमतिप्रदारिता विच्छिन्नजङ्गस्तापरे वितुर्व्यामासुरः एकभावचरणा केचिदेव तदा कृताः केचिन्नेऽपि चान्यशिरसैः पतिता पुनर्पतिता कबन्धायुधर्देव्यागृहीतपरमायुधाः नटदुश्चापरे तत्र युद्धे दूरन्यासिताः कबन्धाचरणशिरसः खड्गशदृशपाणि। त्रिसदृशेति भाषन्ते देवी मन्यमासरा पातिते रत्नाकाश्वैरसुरैः वसुन्धरा अगम्या सा भवन्तन्द्र यत्र भूत्समारणः शोणितो कामानन्द्यासन्देशतृप्रसस्रुः मध्ये चासुरसैन्यसमारणासुरभाजनं षणिनतन महासैन्यमसुरणामृताम्बिका निन्ने छयं तथा वनितृणदाशमाचलम् सजसिंहो महानादामुदसृजनुदकेसर शरीरे व्योमनारीणामसुनी विजन्मति दिव्या गणेशतैस्तत्र कृतं युद्धं मांसुरैः यतेषां सुदुर्देवश्वरिष्टिमुचदिवि ॐ सुश्री मार्कण्डे प्राणसावणिकवृत्तिदेवी आत्मेशासुसेनमोजनं ध्यानम् ॐ उद्यद्भानुसहस्रकान्ति मरुणा क्षमां शिरोमालिकां रक्तालिप्तपयोधरां जपवचि विद्यामभीतिं परम् अस्तां जैर्ददतीं त्रिनेत्रविदश द्वक्तारविन्दश्रियं देवीं वज्रहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ विश्वाचः निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानि शिक्षुरगोपादयो योधिगुणताम्बिकां स देवी सर्वर्षेण बवर्ष समरेसुरः यथा मेरुग्रे सिंहं तोयवर्षेण तोयदः तस्मै चित्वा ततो देवी लीलयैव सुरोत्करान् जघान्तर्गान् बाणव्यान्तरं शिववाजिनां चिच्छेदसधनु सद्योऽध्यायं चातुमोक्षितं विवादः चैव गात्रेषु छिन्नधन्वानमासुरैः सच्छिन्नधन्वा विरतो स्वासु हतासु हतसारथिः तपधावत्तं देवी गडगचरमुदरोसुरः सिंहमाहति गणकेन दीक्षधारेण मूर्धनि आजगान् भजे सभ्ये देवीमपि देवी भगवान् तस्या खड्गो भुजं प्राप्वानरन्दनः ततो जग्रासूलं स गोपादारुणलोचनः चिक्षेप सदस्कुरु भद्रकाल्यं महासुरः जाजुलान्यं तेजवीर्विबिम्बवामतरात् दृष्ट्वा ददापदशूलं देवी शूलमोदजत तदुच्चं ददातीनातीतं स च महासुरः अधे तस्मिन् महावीरे महिषस्य संवधे आजगाम गजारूढश्चारस्त्रीदासनः सोभिषं शक्तिमोचारदिव्यास्ताम्बिका दत्तम् ओंकारामोपादयामास सर्वां भग्नां शक्तिनिबद्धां दृष्ट्वा प्रसमन्वितः शिशेभशामरशूलां पानितभिसाचनन् तदा सिंहसमुत्पतगजगुम्बान्तरिस्तवायुधेन युधे धेनु शरणः युध्यमानो ततस्ततो तस्मानागमं गतयुधादिति संशब्दप्रारितरुणैः ततो विगतमुत्पतनिपदशमिकरणाकरप्राणशिरच्छामृतकृतम् उदग्रचरणे देव्याशीलवजदिभिरतदन्तमुषितले सेवकरालजनिबद्ध देवी लुतगतापान्दचूर्णियमज्योतितम्बाशलबिन्दिपर्णपाणितप्राप्तदान्तकम् उग्रासमग्रवीर्दैवजमानमित्रेण चूर्णजगान परमेश्वरस्यासिनं दूतरं धर्मकं च भोसरणीयमक्षम्यं सञ्चीयमाने महिषासुर माहिषेण स्वरूपेण त्रास्यामस्ताङ्गणकाञ्चन्द्रप्रहारेण गुणचेन वैस्ता वरन्नाकुलतडिता वेगेन कचिदापरान्नादेन विश्वासभवनेनान्यन्पादयामास भूतले निपातपरमधानीकमपदावदसुरसिंहबन्धुमहादेव्या कोपं जगृतोम्बिका सोऽपि गोपान् महावीरघोषणमहीतरासिंहवरदानुचाक्षिशेपचरणादशवेगवर्णक्षन्नामहितैशवशूरित लाङ्गुल्यायनादजादिप्लाव्यां सर्वदत्तसिंहविन्नाशकण्डं कण्डीरगणाः श्वासल्लाजातशमेव सुजयति कृत्स्मात्मादात्मपदन्तमासुरं दृष्ट्वा सा चण्डिका कोपं तत्त्वा साक्षिदातस वैभाषं तवन्दमासुरं तत्याजमायिषं सोऽपि पदो मामृते तथा सिंहं भवसन्त्यो यावत् साम्बिकाशिरः छिन्नति तावत् पुरुषः देवचेत्सागीतं कर्चर्मणादातुदासोर्मागज करेण च महासिंहं तं जगर्षगर्षगर्षतस्तुकरं देवी खड्गेन कृन्दन्तु ततो मासुरो भूयमाशौराजदातदैवशोभयामासत्रैलोक्यं सचराचरगतकृताचकनमाता चण्डिकापानं पुनः पुनः सेवचारुणलोचनः रणजासुरसुपि परिविण्णोद्धभूषणाव्यचिक्षेपचण्डिकां प्रतिबोधरान् सा च तान् प्रेतान् तेन चूर्णयन्ति सुश्रुतके उवाच तमदूतमुखराकाकुलाचनं देवी वाच गर्ज गर्जनं मूढामदयावद्व्याम्यां मया त्वयि वदे त्रयैव किञ्चिन्नशो देवता ऋषिरुवाच एवमुक्त्वा समत्पदसर्वधमासुरं वादिनाक्रमखण्डेशुरिणमुदाढयत् तदा सोऽपि पदाक्रान्ततयाजमुखतदानिष्कान्ते वासुदेव्यवीरसमृतनिष्कान्ते वासुदेवानमासुरा तया मासिनादेव द्रशिद्वानिवारितः तद्वाकृतं सर्वोदतिसेनं मुसकलदेवता गणः तजुपुस्तां। सुरादेवी सदिभिर्महर्षिभिर्दिवजगुर्गन्धर्वपाणं तेजसा पूरयन्ते ध्याये दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामे। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहते वीरे तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवो प्रणतिनं रशिरोदरांसा वाग्भे प्रार्षपुलगोर्गं चारुदेहां देव्यायया ददमिदं जगदात्मशक्त्या निःशेषदेवगणशान्तिसमूहमूर्त्या तामम्बिकामखिल देवमानसपूज्या भक्त्यानतात्मविदधातु शुभानि सहनं यस्या प्रभावमधुलं भगवाननन्तो ब्रह्मारचनैव कुमलं बलं च सा चण्डिकारिल जगत्परिपालनाय नाशाय चाशुभवयस्य पतिं करोतु। यासि स्वयं सुखदिना भवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु मूर्ति श्रद्धा सदां कुलजना प्रभवासलाजा तां त्वां नतास्म परिपालय देवि विश्वं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतु समात जगतां त्रिगुणापि दोषै न ज्ञायसे हरिहरादिभिराप्यपारं सर्वाशयानिलमिदं जगदंशभूतमाभ्याकृताय परमा प्रकृते स्वमाद्य यस्या समस्तसुरता समुदीरणेन देवते प्रयाति सकलेषु मघेषु देवी त्वाजिवै पितृगणा सजते गोचार्यसे त्वमदयेव जनेष्वधा च या मुक्तिहेतुरविचिन्त्यमाव्रता त्वं सुनियतेन्द्रियतत्त्वसार मोक्षादिभिर्विनिर्व्यस्तसमस्तदोषै वेद्यासि सा भगवती परसाहि देवी शब्दात्मिका सुविमलयजुषां निधान मुन्गीतरम्यपदपाठवतां च साम्ना देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरघोरसङ्गा श्रीकैटवारिहृदयैककृताधिवास गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोतमकान्तिकान्तम् अत्यद्भुतं करेतमातरुषा तथापि पदं विरोगसैषा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मोद्यक्षशाङ्गसदृशच्छमियन्न सत्य प्राणात्मवोच महिषस्तवतीव चित्रं कैरीव्यते कुपिताङ्गप्रदर्शनेन देवी प्रसीद परमा भवती भवाय साध्यो विनाशयसि गोपवती कुलानि वीर्यातमेतदधुनैव यदसमेत नीतं बलं सुविपुलं महिषासुरस्य ते सम्मदा जनपदेषु ददानि तेषां तेषां यशांसि न प्रसीदति धर्मवर्ग धन्यास एव निवृतात्मजभेद्यधारा येषां सदा हृदया भवति प्रसन्ना धर्माणि देवि सकला सदैव कर्म न्यदादिता प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसाद लोकत्रये विबलदाननुदेवितेन दुर्गे। यस्विदाहरसि भीतिमशेष जन्तो स्वस्थै स्मृतामतिमतीव शुभां ददासि दारिद्र्य दुःखभयहारिणि कामधन्या सर्वोपकारकरणाय सदार्द्रचित्ता जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दुरन्तयान्तु मत्वेदनो नमयतां विनिहंसि देवेन्द्रेष्वैव किं न भवति प्रकरोति भस्मं सर्वासुरादर्शु यत् प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि शस्त्रभूता इत्थं मतिर्भवति तेष्वपि ते दिशानि खड्गप्रभानिकरविस्फुरणैस्तथोग्रै शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नान्यथा विलयवंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वेतप्रेतशमनं तव देविशील रूपं तदैतव विचिन्त्यमतुल्यमन्ये वीरं जहान्तये पराक्रमाणां प्रगटितैव दया त्वयेतं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च सद्वयकारतिहादिपुत्र चित्ते कृपा समरणेश्वरता च तुष्टा त्वय्येव देवि वरदे भुवनत्रये त्रैलोक्यमेतदखिलं रिपुनाशनेन रागं दया समरमूर्धनि देवि यत्त्वा नीता दिवारिपुरावयमव्यपास्यमस्माकमुन्मदसुरा त्रिभवं नमस्ते। शूलेन पायिनो देवी पाहि खड्गेन चाम्बिके घण्टास्वरेण पाहि चापजानस्वरेण च प्राचाम्रस्मृतिञ्चां च चण्डिके रक्षदग्ने ब्राह्मणात्मशूलस्य उत्तरस्यां देश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ते यानि चादर्धघोराणि ते रक्षात्मस्तभवं खड्गशूलगदादीनि यानि शास्त्राणि तेऽम्बिके करबल्लासङ्गिनी तैरस्मान् रक्ष सर्वदा। ऋषिरुवाच एवं सुधासुरैर्देवैकुसुमैन धनुर्भैस्यादितां धाधृतगन्धानुलेपनैः भक्त्या समस्ते दिशै दिव्ये धूपे सुधूपिता प्रवशा सुमुखी समस्तान् प्रणतान् सुरान् देव्योवाच वृतां दृशा सर्वे तस्मत् वाञ्छितमेव वचो भगवत्या कृतं सर्वं विशिष्यते यदयं निहितस्तस्माकं महिषासुरः यदि चापि वरोदयस्त्वयास्माकं महेश्वरी संस्मृता संदातं नोचेतवनोद यस्य मर्तस्य वीरे संस्कृतिमलाने तस्य वित्तदेवी वै धनधरि सम्पदा वृद्धसंनाथं भवेदा सर्वदाम्बिके। पुनश्च गौरीदया सा समद्भूता च लोकानां देवानुकर्तुं ह्रीं ॐ दुर्गार्पणमस्तु। ॐ श्री उत्तर चरित्रस्य मातृदेवतानुसुन्द भीमशक्ति ब्राह्मणविषं सूर्यसत्त साम्यद सर्वमाश्रितचरित्रपाठे विनियोगः ध्यानं घण्टौ घण्टाशूलहलानिशङ्खमुसले चक्रं धनुसायकं हस्ताब्जे ददतीं घनान्तविलस शीतां सुतुल्यप्रभां गौरीं देयसमुद्भवां त्रिजगतां माधारभूतां मां पूर्वामात्र सरस्वतीमनुभजे शुम्भादिदैत्यादिनी। जगमो सद्र ततो देवी विष्णु वायुदशो देववचनो देवी महादेवी शिवाय शिवनो नो देवता रुद्रायै नमो नित्याय रुद्राय नमो नित्याय गौरीदात्रे नमो ज्योत्स्नायै चेन्दुरूपिणि सुतं नमः। कल्याणे कल्याणे व्रतां वृद्धै सिद्धै गुर्मो नमो नमः। अजयतां भोगवृतां लक्ष्मी शर्वाणि ते नमो नमः। दुर्गायै दुर्गभारायै सारायै सर्वकारणकाय कृष्णाय धूम्रजतं नमः। सौम्याय रुद्राय दादर्शै नमो नमः। नमो जगदीशाय देवी कृते नमो नमः। या देवी सर्वभूतेषु विष्णुमाय नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्यधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। इंद्रियाणामधिष्ठात्रे भूतानां जागलेषु भूतेषु तं तस्यै व्याप्तिदेवी नमो नमः। चित्ररूपिण्या कृष्ण मेतदाभिराजगत नमस्तस्यै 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 नमो नमः। सुधासुरै गुरुविष्णुसया तदा सुरेन्द्रग्रेषु सेविता करोतु सानु शुभे तिरीश्वरी शुभानि भद्राणि वहेत जापदा। या साम्प्रतं ज्योतिदयितापितैरस्माभिरासुरनमस्ते या च सुधासुरभवन्तिना सर्वापदभक्तिविनम्रमूर्तिभिः भक्ति ऋषिर्वाचि उक्तानां देवनदर्बारतीर्थनाथं सा साधुतिष्ठन्ति दरिद्रेण दम्भवाद्रष्टुमर्हति या निरत्नानि मणियोगजाश्वादानि वैभ्रो तैर्गतमस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतं समानितविजितं वृन्दाद्वादशायं दैवोच्चैः श्रवाय अभिमानमहसंयुक्तमेतत्सुधाङ्गणे रत्नभूतमिहानितं सदासि गिरिसोदं निधिरिष्महापद्मसमानीतो धनेश्वरां किञ्जर्गिदौचातिर्मालं क्षत्रं देवारुणां गेहि काञ्चनाप्सरवते श्री तथा चन्द्रमलो यपुरास् प्रजापतेः मृदुर्गान्धास नाम शकृष्णदा पाशश्री राजेश प्रदेश परिग्रहे शोभने सा देवी देवी लोकेश परमेश्वरं दुःखदुःखं कृष्णं तत्सदाकामयताम् अभ्याताभ्य सर्वासु सदागता देवी। मम त्रैलोक्यमखिलं मम देवावदानुगा यज्ञवाहनं सर्वानुवासानुपृथक् त्रैलोक्ये वर्तनानि मम वश्यानुवासदस्य सदा तदेव गदान्तरं जगत्वा देवेन्द्रवाहनं क्षीरोदमात्मेन मधुरत्नं महामरे पुच्छे सर्वसंज्ञा तत्प्रत्यय समर्पितम्। यानि च नस देवेषु गन्धर्वेषु पूर्वेषु च रत्नभूतानि भूतानि तानि मदेव शोभना श्रीरत्नभूतां त्वं देवी लोकमन्वयं स तात्मोच्छा गच्छयोत्रो रत्नभुजोभयं मा वासमारुतं पापेन शुम्भसुविक्रमं भयत्वं चञ्चलापं पाङ्गे रत्नभूतानि येता परमेश्वरमतलं प्राप्स्ये मत्प्रग्रहात् अत्यबुद्ध्या समालोच्य मत्परिग्रहं व्रज ऋषुवाच इत्युक्ता सा देवी गम्भीरान्तस्तायो दुर्गाबोधविद्राय इदं धारते जगत्। देव्योवाच सदयुक्तं त्वया मिथ्या किञ्चित् त्रैलोक्याधिपते शम्भो निशम्भश्चापि किं त्वया यत्प्रतिज्ञा मिथ्या क्रियते कथं श्रूयतां बालबुद्धिः तत्त्वार्थज्ञा या कथा पुरा यो वां सङ्ग्रामयोर्वितर्पयो वहति यो वै प्रबलो लोकेषु व्रताभ्यसति तथागतः शम्भो यत्र निशम्भो वामासुरा मासितां दूतोवाच अवलिप्तास्मि त्वं देवी ब्रूहि मागध त्रिलोकेश महापुन्तष्टिग्रेषु संभयो अन्वेषामि दैत्यानां सर्वे देवानामिति तिष्ठन्ति समुखे देवी किं प्रत्युत्तमे देवस्तुरीशं संयुगेषुपादिनं तेषां श्रीव्यासि सम्मुखं सातं गजमये भोक्ताय शुभाशंसमयो शेषाग्निर्दूतगर्वाघोषसि देव्युवाच फलेषु फलेषु प्रजातिभिराज्ञं कर्मेति किं कर्मे प्रतिज्ञां धनकृष्णं गजमये उक्तं ते यदि देवत्समाधानं ध्यानं नागाधीश्वरमेश्वरं फणिबलो तं स्वरुरत्नावली भास्वरेहलतां दिवाकरनिभां नेत्रत्रयो भासितां मालाकुम्भकपालनीरजकरां चन्द्रानचूडपरां सर्वगेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये जगादो प्रियाहीति मूलं दैत्येश्वरेण वरितबलवान् नयसि मामितुं किं ते करोम्यहम्। ऋषिरुवाच इत्युक्त्वा सोऽभिधावतामसुरो धूम्रलोचनः अतः कृतं महासैन्यं ताम्रिकां भवरसायकतीक्ष्णेस्तासाक्तिपदस्पदे ततो नादं प्रपादसैन्यायां सिंहोदेव्या स्वाहां काञ्चीकृतप्राणदैत्यनजन तस्यामुदाय पुरुषां बद्धा कृत्वा ओम स्वस्ति श्री मार्कण्डेय पुराणे सावणिके देवी महात्म्य धूम्रलोचन मोक्षनाम षष्ठोत्सवत्रे दुर्गार्पणमस्तु। ध्यानम् ॐ ध्यायेऽहं रत्नपीठेषु कलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्गीं सरोजे शशिशखरधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमसविलसच्चोलिकां रातवस्त्रां। चित्रकोद्भासि बाला। ॐ ऋषिर्वाच काज्ञाप्तास्ते ततो दैत्याजन्यपुण्यपुरोगमाः चतुरङ्गबलोपेताजनपितायुधादृशतो देवी श्रद्धा समस्तां सिंहस्य परिधरञ्जङ्गे पतिकान्ते दृष्ट्वा तां समुद्रमतं च वृद्धा आकृशभासुधनसमीपिकात्ता गोपपिचकारुचर्मिका धनपति कोपेन च सा मदनां वशमनुद्धा चूडिपुटा तस्य ललाटकादुं कालिकरालवदनां निष्कन्दस्य भाषिणी विश्रकटोकधरनिर्माला भूषणादि विचर्पैधानशुष्मंसादि भैरवति विस्तारवदना। मया तवाद्रोपहृतौ चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च नेशसि। दृशिरुवाच धावानीतौ ततो दृष्ट्वा चण्डमुण्डो महास्रौ उवाच काले कल्याणे ललितं चण्डिका वचः यस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति लोके ख्याता देवी भविष्यसि। ॐ स्वस्ति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्य चण्डमुण्ड मोक्षो नाम। नवसप्तमोत्सव श्री दुर्गार्पणमस्तु। ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षे धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतामयूखै रमे देव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे चालिते दैत्य मुण्डशबलिपदे बहुलेषु सेनेषु ततो गोप्राधीन चिताशुभप्रतापान्ते सेनकृतमध्येश आद्यस्य भृदित्याश्वरशिखरदायिताकमाचतुशीनीयान्तसबलहृदाकोटिविरणसपञ्चदशराणां कुलानि भैः कुलानि धौम्रकृष्णममाज्ञया कालकादर्दामोर्यकार्यतासुराजदासचर्यदुर्गदुर्धामा इत्याज्ञापसुरपति कुसुमभैरव शासनशिखां समासेन सहस्रे भविरुधा आयतं चण्डिका श्रीमती विष्णुं चासने पुर्यां तन्निघगणान्तरं तदसिंहमानतमतीं सिद्ध्वा निपाकटशरणनन्दनात्मिका कुजप्रणिता धनुजासिंह घण्टानाथवतीमुखादिना देवीश्वरे कालिशिके विस्तारधरणा ताम्रतं वश्यते चेत् चतुर्दिशां विष्णुस्था सर्वश्री परिवारिता एतस्मिन् उपविनाशा चतुर्दिशां भवायां सिंहारमति बीर्बलान्विता भगवन् तदा परिदत्ता वीरेशां देवशक्तिवन्यन्तामसुरश्रीरमप्रजा चण्डिकां ततो देवशरीरादुपनिषन्ति भीषा चण्डिका शक्तिरतुरदिव शिवस्नानि साक्षादं श्रीरामेशानविराजितादुततं गच्छ भगववाशं शमशमयो नरशमशमोचधानोऽधिकर्विदौ ये जाने दानवदातवस्तातेलोकमिन्द्रकृतां देवासन्तोहं शिवश्रीनवा यत्तो नियुक्तो धृतेन तदेव शिवदुतिलकं ददासाके देवादिदेवी सुताचो देव सर्वागत मातृमाशा पुरता जगन्नेत्र तदा ततो विनाद गणेश विश्ववेदवासुतामसतवेदि पुरार्य साक्षात् ब्रह्माण्य मन्त्रभूतेन त्वयेन। निराकृताः महेश्वरि त्रिशूलेन भिन्नविधा परिपालयितुण्यघातेन खण्डं वज्रजयन्ति हस्ताग्रविमोदनतापरे केचिन्सुरागेचिन्नचामावविदाचापरिकार्यप्रतिप्रकाशभिः ॐ स्वस्ति मार्कण्डेयसापृकं इति नमो स्वस्ति दुर्गार्पणमस्तु। ॐ उत्तप्ते रुचिराम रविचन्द्रवहनि नेत्रान्तनोशरयुताङ्कुशपाशशूल रम्ये भुजैः सदतिं शक्तिरूपां कामेश्वरी हृदि भजामि ते दुर्गा। ॐ ऋषिर्वाच निशुम्भं निदं शिशुदेव जगणस्वामी श्रीराम तथा कटुपादा सत्यचन्द्रमान भेदावता देवी दिव्यत्र तशपद देवाशु कटुम गच्छे चंडिका जन्मदेश देवाने चंचकानामल हता ददशिनदमसार देवगणम दिनं घोरम विकान्तरदा चिदापद दश भूतमशिने चरितापि सोमेधापदमशमद वेगासमशमद यामसे देवगवा देवतम जापि सादेव स्थाने तदपराणि यदोनिपादमेन्द्र तदराज भसपनियुक्तदा उद्भज परिचय देवगणम तथा विजनना धरे तत्न चंडिका तम खेतदा तत्न चंडिका च परस्पर सेदेव नरेश विकार कृत्वा दिनं विकास मधुपादे ब्राह्मयामि शिवधरणीधर शिवधरणी ब्राह्मशमदेवेदा अभ्यदावदष्टात्मचटिका चतमायनं देवी जनेश जगद्दामादि आमासा भीतासुरमजसे सकदासुपादरं देवीशुराकृता चालयन सकलां वृद्धिं साधिपां सर्वदां तथा प्रसन्नमखिलं हदे तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप सो निर्बलं च भवन्नव उदकातमे उत्पातमे गा सोल्काये रागासंस्ते सौम्ययोः सरितमार्गवाहिन्या तदा संस्तत्र पातिते ततो देवगणा सर्वे हर्षे निर्वनमानसः बभूवुर्नि तस्मिन् गन्धर्वाललितं जगुः अवादयन् देवानि नन्दोत्साप्सरो गणः पुण्यासुतावाता सुब्रभो दिवाकराञ्जलोचाग्नय शान्ता शान्तातिजगतस्नः ॐ स्वस्ति मार्कण्डे पुराणे सावणिके वनन्दति महात्म्यशुभमोक्षो नाम दशमोत्सवः श्रीदुर्गार्पणमस्तु। ध्यानम् ॐ बालरविद्युते बिन्दुकिरीटां तुङ्गकोचानयनत्रय युक्तां स्मेरमुखिं वरदाङ्कुशपाशा भीतिकरं प्रभजे भुवनेशिं। ॐ ऋषिर्वच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावने पुरोगमस्तां कात्यायनीं तुष्टुभूरिष्टलाभां विकासे वक्त्राब्ज विकासितासा देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं परमेश्वरि देवी चराचरस्य आधारभूता जगतस्त्वमेका मयि स्वरूपेण यतस्थितासि अपां स्वरूपस्थित्या त्वयैतत् नाप्यायते कृत्स्नमरङ्गवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समसमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्ता तव देवी वेद स्त्रिया समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयेतत् काते स्तुति। स्तव्यपरापरोक्ति सर्वभूतादा देवी स्वर्गमुद्धानि तं स्तु एका भवन्तु परमोद्य सर्वस्य बुद्धिरूपेण जनसति संसदे स्वर्गापवर्गे देवी नारायण नमस्ते कलाकाशादि रूपेण परिणामप्रदायिनि विश्वसो प्रथम शक्ति नारायण नमस्ते सर्वमंगल मंगल्ये शिवे सर्वादशादिके शरणत्र्यम्बके गौरी नारायण नमस्ते सृष्टि विनाशानां शक्ति बुद्धि सनातनी गुणाश्रय गुणमय नारायण नमस्ते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्थ देवी नारायण नमस्ते हंस युक्ति महानस्ते ब्रह्माणि रूपधारणे कौशमचरिके देवी नारायण नमस्ते त्रिशूल चंद्राय धरे महाशवाय माहेश्वर स्वरूपिणी नारायण नमस्ते मयूर कुकुर प्रदेवा शिव धरेणगे कौमार संस्थाने नारायण नमस्ते शंख चक्र दाशांक गृहीत परमायुधे प्रसिद्ध वैष्णवी रूपे नारायण नमस्ते गृहीतोग्र महाचक्र दशोत वसुंधरे वराहरूपिणी नाशिवे नारायण नमस्ते नृसिंह रूपे नोग्र हतुदते कृतोदमे त्रिलोकत्राण सहिते नारायण नमस्ते किरीटिनि महाबले सहस्रणे नोज्जले ऋतुप्राणाय चंद्र नारायण नमस्ते शिवदूति स्वरूपेण हतुदते महाबले गौरूपे महारावे नारायण नमस्ते दंशकलाल शिरोमाले घोषणे चामुण्ड मुद्मंत्रे नारायण नमस्ते लक्ष्मी महाविदे सरस्वती महारात्रि महाविदे नारायण नमस्ते मे सरस्वती वरे भूति भावृतमसि यत्र प्रसीद नारायण नमस्ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते देवस्त्रायिनो देवी दुर्गे देवी नमस्ते एतदेवतनं सौम्य लोचन त्रिभुजनं पात्रस्य भीतिवकाते नमस्ते ज्वालाकलाल शेष सुसुदनं कृष्णं पादनो भेद भद्रकाली नमस्ते हिरण्यसिद्धे तेजं सूर्येण पर्याजगत् साकण्डपादनो देवी भावि वरसदानि वा असुरसेवचा पंकज सर्वजल शुभाय कनक भद्र झटिके दामनतावयम् रोगान शेषान पहंसे तुष्टा रुष्टा तो कामान सकलान भिष्टा त्वामाश्रितानां नदीपनराणां त्वामाश्रिताया श्वेतं प्रयान्ति एतत्कृतं यद्गदनं त्वयाद्य धर्मदृशां देवी मासुराणां रूपैरनेकैः बौद्धात्ममूर्तिं कृत्वाम्बिके तत् प्रकरोति कान्यान् विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु भाग्येषु च कत्वधन्या ममत्वगर्तेति मातकारे विभ्रामयते तदेव विश्व रक्षांसि यत्रोग्रविशासनागा यत्रारयोदस्य बलानि यत्र दवनलो यत्र तथा वन्दे तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसि ते विश्वं विश्वेश्वर वन्द्या भवति भवन्ति विश्वासया ये त्वयि भक्ति नम्रा देवी प्रसीद परिपालय नो निभीते नित्यं यथा सुरवधा तदुनैव सत्या पापानि सर्वजगतां प्रशमं नयासु उत्पादपाकजनितां च महोपसर्गं प्रणतानां प्रसीदतं देवी स्वध्यारणे त्रैलोक्यवासिनां लोकनवर्धव देव्युवाच भरतां सुरगणा युवरं यन्मनसि च तद्यं प्रणतं प्रेच्छामि जगदामुपकारकं देवोजो सर्वाबाधा प्रशमनं त्रैलोक्यस्य कृष्णमेवकार्यमस्मद्विनाशनं देव्युवाच वै वसुन्धरे प्राप्तं मेघेषु वर्षं वच तदा ब्राह्मण गुरु ओम स्वस्ति मार्गणे देवी श्री दुर्गार्पणमस्तु ध्यानम्। ॐ विद्युदाम समप्रभा मृगपते स्कन्दस्थितां भीषणां कन्यामे करबालखेटविलसत् हस्ताभिरासेवितां अस्मैशग्रगदासिकेटविशिखां चापङ्गुणा। जननी बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ओम देवी वाचे विष्णु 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 समय तथा संभाग सकलम बंधम रसम शस्त्र दुर्गेटम रासम विष्णु दुर्गातम तद्वदपदम शुभमयो अष्टम चतुर्दशाम नवम जय केशव शनि जय विभक्तम महाविमोदम नैत्यम सुतम किजन धन शाब्द विष्णु दिनार्दन जय विवेश शत्रुधर्म भयम दश दश दिवान भविष्य दश मानवेदन मानवतम समय तथा सदा भक्त परम सदन उदार अवसरगण श्री नमः शब्द तथा शब्द तथा शमीन तथा पठित समय कृते मातर माता तथा विषय सर्व धर्म बलि प्रदान पूजा बलि कर्म सब सब तथा पूजा सब विषय तथा बलि बंद हो चुके हैं, पहले से लगा रखा है। ॐ नमश्चण्डिकायै। ॐ प्रथम चरित्रस्य ब्रह्मर्षि महाकाली देवता गायत्री छन्दनन्दा शक्ति रक्तन्तिका बीजमग्नितत्त्वं ऋग्वेदस्वरूपं श्री महाकाली वृत्तर्थे प्रथम चरित्रजपे विनियोगः ध्यानम्। ॐ खड्गां जाग्रगदेषु चापपरिघां शूलमुशूलिं शिरा शङ्खां सन्दधतीं करे श्रीनयनां सर्वाङ्गभूषावृतां नीलाश्मदुतिवासपाददशकां सेवे महाकालं कैटभम्। ॐ नमः चण्डिकायै मार्कण्डेय वायसावणे सूर्योदयो यो मनुकृतिदेशमा ईशामय तद्वद्वित्राद् गतो मम महामानुभावेन तवन्द्राधिपः स बभू महाभाग सावणितन्योनवे स्वरोचिषेन्द्रे पूर्वं सुरतो नाम राजा वसमन्ते तस्य पालेध सम्यक् तस्य तैर्भवति तदा स परमायातो राजोवाच गम करोमि किमेन मनतेष प्रतिशुनिश्चमार्कण्डे वादततसोजित विपरमतमनिं समसौ समाधिन विशुद्धि पार्थिव सतमकृत्वा दानयदानं तेन समेन पशुकदाकाशिकतपश्य पार्थिवौ। राजोवाच भगवता महामा ब्रजमिजामि कदस्तकायिन्मे मनसा कश्चिदाय मेना भगवतो गत राजस्य राजाङ्गेषु कुलशुभितदान्तोगी जानतोऽपि गदागे समेतमे सतमसेतृत प्रते दारे प्रतिदोषितः स्वजनेन स्वजने च दन्तते स्वतथापि तदमिषतां तथापि दुःखितः दोष विषयमन्तकुशमानसौ तद्गेतनमावे हरे जय जय समेत जगत मोहाय महामाय तया विशदे विश्वं चराचरं भवति मुहूर्ते सा विद्या परमा मुक्तिर्यत्र सर्वेश्वरेश्वरे राजवाच भगवान् गायसा देवमयदिया भवान् भवति कर्मधुना स कर्मशिकं जगं द्रवस्य देवी स्वरूपाय तद्वा तत् सर्वदोमिञ्जामि ततो ब्राह्मितां देवानां मां विवदे सा यदा उत्पन्नता लोकेशां देवी भगवान् प्रभुः तथा दावसरो प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं सुंदरी परा पराणा परमात्ममेव परमेश्वरी सोऽपि निद्रावशं कागदास्ते सदस्तां शक्तिमान् भवेत् सातमेतं प्रभावेण सुन्दरोगे संस्तुतां महेतुरादशामसुरोमकेटवमरोदं जगत्स्वामी जीमान्तु लघुं बोधसके धामस्य हरिस्तु मयासुरोश्रीवाच एवं तदा देवी धामधेतमेतसा विष्णुप्रोर्धादयनेन्दुमुद्गेटवं नेत्रासनादिबाहुदर्शिनि दूरसंजगमगतसेदस्तु ब्राह्मणेभ्योर्जन्मनाम् उदस्तो जगन्नाथस्य मुक्तोजनाथना एकाणो यन्ते नाथदशततेस्तो मधुकेटवेदात्मान् क्रोधसमेतावन्तु ब्राह्मणां जन्मोत्सवं समताय दस्तानो देव भगवान् हरे पंचवर्षसहस्राणि ब्राह्मणेन्द्र गृहं तावाभिमतो महामाय भगवतो वन्मतो महावितो व्यारणवेकस्वयं भगवान् वाच भवेतामदेतुषमवाद्यवापवेकमेकवेत्राणायतापदीमृतं नमः वन्ताभ्यां सर्वमापवयं जगतं विलोकिताभ्यां भगवान् कमलीक्षणं गावां नेत्रोऽवाच तदेक्ता भगवान् सकलजगदा वृथा वृथा एवं मे समुत्पन्ना ब्राह्मणा स्वयं ब्रह्मस्या देवास्तु भुवनेश्वरं वदामि ते ओम श्री मार्कण्डेय जय श्री नंदगोपाल श्रावण मंत्रे देवी माता नामधो प्रथम श्री दुर्गा अर्पणमस्तु मध्यम चरित्र श्री मार्कण्डेय वैष्णव श्री दुर्गा विजयस्तम श्री स्वरूप श्री मार्कण्डेय प्रथम चरित्र जपे विनियोगः ध्यानम् ओम अक्षसकरशुङ्गरी सुकुलिशां पद्मां धनुष्कुण्डिकां दण्डां शक्तिमसिं च जन्मजलजं घण्टां सुराभाजनं शूलां पाशसुदर्शने च ददति हस्तै प्रसन्नाननां सेवे सैर्भवर्धिनी भीमा लक्ष्मीं सरोजस्थिताम् ओम ह्रीं श्री वासुदेव समाधितं कुटुम्बं पुरपणेश्वराधिपदेवाच प्रदायितं जितोऽस्रादेवदेवदेवदेवदेवयोनि प्रजापति पुरस्कृत चकार शिवा ततो देवी त्रिशूलेन कदया शक्ति वृष्टिभिः मात्रापदयामास जीवनमोहिता भानुसहस्रकान्तिमरुणा क्षौमाशिरो मालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिमराम् हस्ताब्जै ददति त्रिनेत्रविलसा वक्त्रारविन्दश्रियम् देवी बद्धहिमांशुरत्नमुकुटां वन्दे रवीन्द्रस्थिताम्। ओम यदा मेरु गृहे सिंहं दैवर्षं ओंकाराविहदं धूमवाद्यामसेन्द्रां शक्ति शूलं पाणे छिन्नति तावत् पुरुषा ध्यानम् ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिवधेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमभिगरे रुद्वहन्ते त्रिनेत्रां सिंहस्कन्धानिरूढां त्रिभुवनमखिलं तेजसा पूरयन्ते ध्याये दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामे। ॐ ऋषिर्वाच शक्रादयः सुरगणा निहितेति वीर्ये तस्मिन् दुरात्मनि सुरा रिवरे च देव्या तां तुष्टुवु प्रणति नम्रशिरोधरांसा वाग्वेन्द्रहर्षपुलगो गमशा देव्याय तथमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामाम्बिकामखिलदेवमहर्षिपूजा भक्त्यानता स्मविदधातु शुभानिशान यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मारचनैव तुमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाशाय चाशुभल समति करोति या श्री स्वयं सुकृतिना भवनेश्वरलक्ष्मी पापात्मनां हृदया हृदयेषु बोधि श्राता सताङ्गुलजना प्रभवशलज्जा तां त्वां नतास्म परिपालय देवि वेशं किं वर्णयाम तव रूपमचिन्तमेद किं चातिवीरमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणाधिकेषु हेतु समस्त जगदां त्रिगुणाभिदोषै न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत अव्याकृताहि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन कीर्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै ते त्रिगणश च तृप्तिहेतु रोचायसे त्वमदये भजने स्वधा च या मुक्तेन्दुरविचिन्त्यमहावृतात्वमभ्यास्यसे शून्यतेन्द्रियतत्त्वसारे मोक्षादिभिर्मुनिभिरसमस्तदोषै विद्यासि सा भगवती परमाहि देवी। शारदा। विमलं यजुषा निधानं बुद्धिगीतरम्यपदपाठवतां शसाना देवी त्रयी भगवती भवभावनाय वाकाच सर्वजगतां परमादिहन्त्रि मेराश्रीदेवी विदिताखिलशास्त्रसारा दुर्गा दुर्गभवसागरनौरसङ्गा श्रीकैटवारिणृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहस्रममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तमद्भुतं वरेत्वमातरुषा तथा वै वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी गोपितं मुकुटीकरालं बोध्यं शशाङ्कसदृशं प्राणां मुमोदमयि जीव्यते गुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सत्यो विनाशयसि कोपवती कुलानि देव्यातमेतदतु नैव यदस्तमेत नीतं बलं सुविपुलं महिषासुरस्य तेषां पदाजनपदेषु धराणि तेषां यशांसि न प्रसिद्धति धर्मवर्ग धन्याः एव निवृत्तात्मजभृत्यदारा येषां सदा हृदयदा भवति प्रसन्ना धर्माणि देवि सकलानि सदैव कर्माण्यदादिता प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रये विपरदा ननु देवि देव दुर्गे स्मिता हरसि भीतिमशेष जन्तो स्वस्ते स्मृतामतिमतीव शुभा ददासि दारिद्र्यदोषभयहारिणि काकुदन्या सर्वोपकारकरणाय सदा चित्तौ एभिर्वधैर्जगदुपैति सुखं तते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मात्वेति नूनमयिता विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रं लोकान् रिपवोऽपि शास्त्रभूता इत्थं मतिर्भवति तेष्वपि ते खड्गो प्रभानिकरविस्फुरणैस्ततोगे शूलाग्रकान्तिनिभयेन विशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां गतेतत् दुर्वृत्तवेदशमनं तव देवि शीलं रूपं तदैतनिजन्तमतुल्यमानैर्वीर्यं जहान्तदेव पराक्रमाणं वैरेष्वपि प्रकटितैव दया त्वयेह केनोपमा भवतु ते सपराक्रमस्य रूपं च शत्रुभयकार्यतिहारिगोत्र चित्ते कृपा समरणे शूरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि देवि हत्वा नीतादिमस्माकमोन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन काम्बिके घण्टास्वनेन पाहि चापचानि सुनेन च। एव स्तवदियुक्तां देवं तत्र पार्वती भजतं चञ्चलाभाङ्गे ॐ नागाधीश्वर विश्रामणिबलो तं सुरनावली भास्वरे हरदां दिवाकरनिभां नेत्रत्रयो भासितां मालाकुलकपालनीरजकलां चन्द्रार्धचूडाम्बरां सर्वागेश्वर भैरवाङ्गनिलयां पद्मावतीं चिन्तये। ओम ऋषिरुवाच सिंहो देव्या सवनः हे चंड हे मुंडे बले श्री दुर्गा परमस्तु ध्यानम्। ॐ ध्याये रत्नपीठे शुककलपटितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशि सकल धरामल्लकिं वादयन्ते। अहलाराबद्धमाला नियमित विलसच्चोलिका रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुर मधुमदां चित्रकोद्भासि भालां। ओम ऋषिर्वाचां पादेना ग्रम्य जैवान्य वर्षा निपात जैवर्णस्य सर्वत्र निमित्त मुखे श्री। जगन्नाथ गुजरात क्षणिन सर्वसुराग्न सर्वश्री भीमा भीम भीमाजी नमः करुणां करुणां तरङ्गिताक्षे धृतपाशाङ्कुशबाणचापहस्तां अणिमादिभिरावृतामयूखैः रहमेव विभागे भवानि। ओम ऋषिर्वाचो तदा गोपनदीनचिदा शुभमदामध्यो विसर्जनतेन आद सर्वदेता सुरसिद्धिदा कपूलं चतुर्षिदर्शितनियानि फलिता कोटि वियानि पंचाशदस्रामग्राणि वै शतग्राणि धमननियत भाग्या कार्गार्धोर्धमार्य कार्यतासुराः युदादेव सजरियदेवाग्या सर्वति शम्भोभैरवनासः निजगं सुमासेन सहस्रवैर्वृदाय जनिकादृष्टाद श्रीमति विष्णु व्यासनि सूर्यं श्रीगणात्र युदा सिंह महाराधमदीप शरीरे भवश्रमे तदपचनिकामे देवसेदरूपं तदपिता पूर्णमालं तदपदेवताचक्रसुरं देवाय शिवान अग्रचक्रकुण्डलवायता ब्राह्मणशक्तिरूपं माया सर्वशरणसुजलबलधने मायबलिया प्राप्तधनेका विभूषणा भगवान् शक्तिदश भैरवकरवाला योधमाय ज्ञानमेका गौरवं देवकृष्ण शक्तिगौरवसंता श्रांग कृष्ण साई वैयक रमद्र हरि शक्ति नारसिंह सिंह प्रति चतुर्शम प्राप्त परिशीलन सन्निधि वज्रहस्ता सदा प्रेमी Om. उत्तप्तहेम रुचिरां रविचन्द्रवहने नेत्रां धरोषरयुतां पुष्पशूलं ब्रह्मेर्भुजैषदें शिवशक्तिरूपां कामेश्वरीं हृद्भजामि हृदयेकाम्। ॐ ऋषिरुवाच ध्यानम् ॐ बलरविद्युद्बिन्दु किरीटां तुङ्गकुचानयनत्रययुक्तां स्मेरमोहिं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशम्। ॐ ऋषिर्वच दिव्याहति तत्र महासुरेन्द्रे सेन्द्रासुरावनि पुरोरमासां देवी प्रपन्नति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वर पाहि विश्वं त्वामीश्वरि देवी चराचरस्य आधारभूता जगतस्त्वमेका माहि स्वरूपेण यतस्थितासि अपां स्वरूपा स्थितया द्वैता दाप्यायते कृत्स्नमनन्तवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया समोहितं देवी समसमेतं त्वं वै प्रसन्ना भुवि मुक्तिहेतुं विद्या समस्ता स्तव देवी भेदा स्त्रिय समस्ता सकला जगत्सु त्वयैकया पूरितमवयेतत् काते स्तुति स्तव्य परापरोक्ति सर्वदा देवी सर्वस्य बुद्धिरूपेण जगति संस्थिते स्वर्गापृते देवी नर्मदे देवाकाशादिरूपेण परिणामप्रदायिनी स्वसफलो सते नमस्ते सर्वमंगल मंगले शिवे सर्वाधिशादिकम्बके गौरी नारायण नमस्ते सृष्टि विनाशना शक्ति विनाशना निर्गुणस्य ब्रह्मे नारायण नमस्ते शरणागत धीरात वैद्य प्राण सर्वशक्ति देवी नारायण नमस्ते सरस्वती महारते ब्रह्मणि रूपधारिणी कौशाम जगते देवी नारायण नमस्ते सूर्यचंद्राय धरे महाशपायिनी भाय सरस्वती नारायण नमस्ते बेलको प्रभुते मासुधरेणे कौमार्य रूप संसारे नारायण नमस्ते शंकर आशांग कृत परमाविदे प्रसिद्ध वैष्णव नारायण नमस्ते अगतोग्र महाचर दशो सुंदरपाद रूपणे शिवे नारायण नमस्ते नृसिंह रूपेण डोगेण गान्तुमेधाविदोतमे दैवगत्राण सहिते नारायण नमोस्तुते महावज्र सहस्रनाम जले पितृप्राण हरे जय श्री। शिवदूते स्वरूपेण हृदय महाबले गुरुवे महारावे नारायणी नमस्ते दत्साकरालभद्रे शिरोमाला विभूषणे चामुण्डे पुरभद्रे नारायणी नमस्ते लक्ष्मी लजे महावेन्दे नारायणी नमस्ते लक्ष्मी लजे महावेदे शशिपतिस्तुत्रे महाराधे महावेदे नारायणी नमस्ते मेरे सरस्वती द्वरे भूति भाप्रमितामसि यदे तं सीदेशे नारायणी नमस्ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयवस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते। एतदेव सौम्य लोचनत्रयभूषितं पात्वसभीतिभ्यः कात्यायनी नमोऽस्तुते। ज्वालाकलालभद्रग्रमशेषासुरसुन्दरं त्रिशूलं पातु नोवीतिर्भद्रकाली नमस्ते। शिरसि तेजांसि जगत् सा घण्टा पातु नो देवी भव्यविष्णानि वा असुरासि भाषा पक्षेषु शोभाय खड्ग भवतु चण्डिकेतां धावयामि। रोगन शेषान पांसि तुष्टा रुष्टा तु कामान सकलान विष्टान् त्वामाश्रितानां न विवनराणां त्वामाश्रिताया श्रितां प्रयन्ति ते तत्कृतं याद्गदनं त्वयाद्यं धर्मं द्विषां देवी मासुराणां रूपैरनेकैः भवदात्ममूर्तिं कृत्वा विकेतात् प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च गद्वदन्या मम त्वनर्ते धीमान्धकारे विभ्रमयते तदेव विश्वं रक्षांसि यत्रोग्रविशाचनाः यत्र रयोदस्य बलानि यत्र दावानलोकत्र अतामे मध्ये तत्र स्थितं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका सीते विश्वं विश्वेश वन्द्या भवतु भवन्ति विश्वासायाये त्वयि भक्ति नम्रा देवी प्रसीद परिपालय नोर्वीते नित्यं यदा सुरवरा तदुनैव सत्या पापानि सर्वजगतां प्रशमं नयासु उत्पातपाकजनितां च महोपसर्गान् प्रणतामनुजतं देवी श्वध्यानि त्रिलोकवासिनां मेटे त्रिलोकनमृतः देवी जवर्दाहं देव स्वर्गणां देव रमणशेषः देवमृतं रेचामि जगदामुपकारं देववसु सर्वावदा वसुं देवलोकसुखेश्वरी एवमेव कार्यमसु देविनासु जीवसर्वैः शोभनशोभजैवानभद्रतिमास्रो नन्दगोपि हेजात सुधाकरसमादस्तनाशे ईशान्याचलिवासी परमितरो दृढ तत्रैव च अवदेशामि चक्रभागमहासनं दुर्गा देवी सर्वे ॐ वेदोधाम समाप्रभा भृगपते कन्दस्थिता भूषणा कन्याभि करवालकेटविलस हस्ताभिरासेवितां हस्तैश्चक्रगदासिकेटविजकां चापं गुणां तर्जनी बिभ्रामलात्मिकां शशिधरां दुर्गा त्रिनेत्रां भजे। ॐ देवी वाचा देवी न योगात् कदाचित् समविषयि तस्मान् वैतन्माहात्म्यं समाहितैः श्रोतव्यस्ता भक्त्या परं सुस्थिरमिदम् उपसर्गान् शेषान्त महामर्षदां तदादिमुत्पादं ध्रुवात्म समयन्व यद् सम्यक् नितमादनेव सदा मोक्षामि धारितरत्र मे सदा बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सामच चरमच विश्रमेव च जानता वान जानता वा बलिपूजा कृतं प्रतिष्ठामे प्रीता मानि अवदा कृतं सर्वकाले महापूजा क्रियते अजवस्वे तस्सां वैतन्माहात्म्यं सुता समृदा सर्वादा विमुक्त सदा सदानुदा मनुष्यप्रसादेन भविष्यन्ति न संशय श्रुतमविदं महात्मता सुतस्वा पराक्रम युद्धेषु जायते निर्भवान् कृपा संजय अनुशान्ति कल्याण जपदे नंदजकुल अम्बुत्सा मानव शृणुतां शान्ति करुणे सर्वत्र तदा दर्शने रपिडा जुगलासु मानव शृणुयाम उपसर्गासु यान्ति रविडा दारुणा दोषं च निवेदेशां सुसुम जायते बालकामि भूतानां बालां शान्तिकारकं संगात विजयणां मेति कर्मदोन् निर्वृत्तानां शेषां बलहानिकरं परं रक्षोपद्विजाचारं पटादेव नाशनं सर्ववेदन महात्मं श्रीधिकारकं पशुपुष्पाके धूपे जगन्नाथ दीपसमस्तुमैः विप्राणाय भोजने होमे प्रोक्षेण हरणिजम् अन्यस्य विधेन भोगे प्रदान श्रेण्या प्रीतिर्मे क्रियते सास्मिन् सकल सुचरितेष्वे श्रुतवन्ति भावनदारुगं रजति रक्षां कृते भूते विचरणं वेदनम युतेश्वरतं यन्मे दुष्टे दिवरणं तस्मिन् वैकृतं मया पुत्रं जायते युष्मामेश्वर याच याच ब्रह्म शिवीकृताः ब्रह्मणाजिकृतास्तस्मै चन्द्रमामदे रण्यप्रान्तरेवापि दावानि परिवारिता दश विप्रावृता शून्य शिकृतो वापि संविभागं यातो वन्य वनस्तवि त्रयकृते जाग्यप्तवन्ते वदतो विवा आकृतव अतेन बोधे मानवे तत्र शास्त्रेषु संग्राम विस्तारणे सर्वादासु घोरासु समानमाद चरितं अनुचित संकटा भोराज सिंह सुवर्णस्ता धूरादे पलायते सिद्धवर्धरितमव श्रीशीलवाच इत्युक्ता सा भगवते घटनिका विक्रम पश्यामि देवानन्तरे वदति यदा तेपि देवा रत्नकास्वादि कर्ता पुरा एकभागया सर्वे निग्रहणि धारया ते तच देवता देव्या नीतचुम्बे देवीर्भयुधि जगतस्मिन् तस्मिन् दिवाकर विक्रमे निशुम्भे जमानाग्ने शेषा पादात्मायो हेमवति देवी सा निताय विनपुना सम्यक् भूप जगत परिपालनं ते तन्मयते विश्वं सैव सूर्य प्रसूयते साजिता विज्ञान दुष्टा वृद्धि प्रजति व्याप्त सकलं ब्रह्मांड मणेश्वर महाकाले महाकाले महामहेश्वरभ्य सेवकाले महामणे सेव श्री भवतिजा तिम करोति भूतानां सेवकाले सनातने भावकालेनां सेव लक्ष्मी वृद्धि वृद्धाग्रहे सेवा भावे तदा लक्ष्मी विनाशाय जायते स्ता संभोजिता पुष्पे धूपगन्धादिविस्ता तदा देवितं भूत्रां च मुनिं धर्मे गतिं शुभां ओम सदस्य मार्गणे प्रसावणिकवनते हतफलसुदिनां दासोत्सव श्री दुर्गार्पणमस्तु ध्यानम् ओम बालार्पणलाभासं चतुर्बाहुलोचनाभासं विमलाभीतधारिं विश्वामजे ओम ऋषिर्वाचितकृतं भूपदेवात्मतं जमुरास देवीदं धारित जगत् कृतं गृहते भवति सुमाया तया त्वमेव विश्ववेशे वनिमेघ्न मोह्यन्ते मोहिता चैव मोमिषति जापरे मम वै महाराज शरणं परमेश्वर वरदा सेवरणं भव दुर्गा प्रगदा मार्कण्डेयवाचित सुमच श्रुता शरणदिप प्रणिपत्य महाभागं तामश्यं श्रद्धाव्रतं अत्यनाच प्रणेन च जगां सदस्तवसे सच विश्वमावणे दर्शनार्थं हमाय भस्ते देवी शुक्तं परं जपन् तस्मिन् पुलिने देव्या कृता गोधिमयी पुष्पदुपाकितर्पणैः निराहारं निदाहारं तर्पणसमासमाहितं एवं समाराधयस्त्रोस्त्रीभिर्वशेधात्मनः परितुजागताते प्रत्यक्षं प्राचण्डिका देवी वाचा यत्प्रतते त्वया भूपद्वयजकुलन्दनं मतदुराभ्यतां सर्वदुषतामिदं मार्गणीवाचितो पर्वते निपो राज्यमिषं जन्मनि अदृजन जयवराजभद्रसुबलं बलासोऽभिवेशततोऽध्यानवरण्यमानसा भवेतमिति प्राज्ञसमुचितकारकं देवी वाचा स्वरूपेण परिणमते सोमराज्यं प्राप्स्यदेवान् हत्वा निवर्तते तत्र भविष्यति प्रदेशे भूय सम्प्राप्यते जन्मति पाद्वसदा सा मणिकोणा मणर्वान् भूय भविष्यति वैश्यवयतो यश यशवरस्मतिवाचिता धम्राजं संसितज्ञान भविष्यति मार्कण्डेयवाचितो देवी ताविलक्षणं परं भगवान् सत्य भक्त्या ताभ्यमिष्टातं देव्या वरणं सदस्यते। ओम शंडिकाय नमः शंडिकाय नमः शंडिकाय नमः शंडिका प्रथम चरितस्य ब्रह्मर्षि महाकाल देवता चिन्तनदा शक्ति रक्तंदिका वीजमुनिस्तत्त्वं निर्वेद सर्वं महाकाल श्री महाकाल प्रथम प्रथम चरितवे विनियोगः ध्यानम्। ॐ खड्गं जाग्रगणेषु चाप परिघां शूरभूषुण्डिं शिरः शङ्खां सन्ददतीं करे श्रीनयनां सर्वाङ्गभूषितां। महाकालिकां सेवे महाकालिकां यामास्तौ स्वपिते हरौ कमलजो हन्तो मधो कैटवम्। ॐ नमः मार्गण्डे वाचं सावर्णि सूर्यतनयो योमनपतिदेशम् स्थापितं महामानि भावेन धमनन्द्राधिपसभो महाभागसावर्णिधनियोरवेः स्वारोजिषेन्दरे भूतचित्रसमुद्वासुतो तस्य पालितसमये प्रजापुत्राणि भूषद्रवो भुवा कोलाविध्वंसेवे बलविध्वंसिनः सदा दशदेवयुद्धमति प्रबलदण्डिनः न्यूनिर्विशते युद्धे गोलाविध्वंसिभिर्जितः ततो सपुरमायातो निजदेशाति भगवदाकृतमाभागते सदा प्रबलायभिः। मम मम वैरिवशं यादा तत्सम्यक् वै शीलैस्तैः गुर्वति संव्यया सञ्चितसुदुःखेन च तत्र सवृषस्तेन भवितुस्तत्तं भवितु प्रत्युवासितं वैष वृषमध्वनि भविष्यवाचमतेन वसुधनाङ्गुले पुत्रधारणसदनाथं सर्वेन सोऽहं नवेदपुत्रं गुजरात्मिकां ऋतुसुरां चन्सदा किं न तेषां किल क्षेमं क्षेमं किं न सामर्थ्यं किं कथं तेन किं न वै सुधाराजोवाच ये निरस्तभानुते बुद्धधारणते विरधने तेषु किं वदसि मानसं वैश्यवाच वैभवतता ब्राह्मणसुतमजा किं करोमि वदाति मनुष्यामरा ये सुन्दरपतिस्यं धर्मते रागदपतिस्वं हार्दं साधितुषिमेव किमिदन्नाभिजानजान विमामदे प्रवचितं गणेश बन्धुषो ईशा तेषां कृते विश्वासविनयं जायते समाधिर्नाम ऋषिरुवाच ज्ञानमस्ते ज्ञानमस्तस्य प्रत्यभिषेक गोचर विशेष समापकयाति किं तिथो नहि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादय ज्ञानं धर्मशां तेषां लोभावृत्तिमकाराय न वेदां किं वचसि तथापि मम दावर्ते मम तया सा विद्या राजोवाच भगवान् कायस्य देवमामिति यावान् विबोधनार्थाय हरिणे विश्वनाथ तेजसः प्रभुः ब्रह्मवाच तं स्वाहा तं सदा तमिष्टकाय सुरात्मिका सदात्मचरित्रिधर्मद्रां सन्ध्या सावितं देवी जननी श्रद्विषां Shri दुर्गार्पणमस्तु। ध्यानम ओम ओम भानुसहस्रक्षमां शिरोमालिकां रक्तालिदेवरां हस्ताब्जदेव देवीं पदेवान्तरनोकटां वन्दे ओम ऋषिरुवाच यन्मनसर्वमङ्गलमसर्वदेवशिशिरगोपदेवताम्बिकां सदेवीं सर्वशर्वसमृद्धमेरुग्रे सिंहभैर्वशेन तो यदा तदचितदेवीलेवसर्वोत्करां या दुर्गापनितं जीवजं सद्यजं सस्मचितां जिदासेवकर्षिनुगणनाशुकैः सचिनधनादोदासुरदारदेवदावतां देवकर्षितनुसुरा सिंहवादे घटकेन त्रिसारमदनजगावजयसेवदेवदिवेगा तस्यागणिको शूरं भगनां शक्तिं भगनां शक्तिं भगनां देवी गृद्धा तदा तदा महाद्रोमयमाचमराजशोभयामास ते लोकं सदाचरं तथा कृता जगन्माता चण्डिका पानतपसुरसूर्यबलिदण्डिका सा शतान्विनां देवी उवाच गजगजणमूढमदयाद्वाम्यहं ऋषिरुवाच एवमुक्त्वा पदिनाग्रम्य कण्ठे च धूलेन मदाढ्य तत् सुव्युदाकृत्यान्यमुखान्ततः अधिष्ठादेव देव्या विष्णुसमृता अधिष्ठादेव सीतमणिवृणसुराजमातृदेव श्रीसिद्धनिवाद तद्वागतं सर्वं देति सर्वनाथ सकला देवता गणाः। मोक्षनाथ श्री दुर्गार्पणमस्तु। ध्यानम् ॐ कालाभाङ्गडाचैरकुलभयधामौलिभयदेन्दुरेखां सङ्गं चक्रं कृपानं दृशमपि करे तद्वहन्ते त्रिनेत्रां सिंहस्कन्धानिरूढां त्रिभुवनमखिलं तेजसा पूरयन्ते ध्याये दुर्गां जयाभ्यां धृतिपरिवृतां सेवितां सिद्धकामे। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहिते वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या दान्तुष्टुगुणशिरोधरांसा वाग्भिर्हर्षपुलगोर्गमचारुदेहा देव्यायया तदमिदं जगदात्मशक्त्या निःशेषदेवगणहतिसमूहमूर्ध्या तामाम्बिकामखिलदेवमहर्षिपूजां भक्त्या नदास्म विदधातु शुभानिशानां यस्या प्रभावमतुलं भगवाननन्दो ब्रह्मारचनैव तुमलं बलं च सा चण्डिका जगजगरिपरिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्री स्वयं सुकृत्या भुवनेश्वरलक्ष्मी पापात्मना कृतधिया हृदयेषु बुद्धि सदा सदा कुलजना प्रभवाशलजा तां पालय देवि विश्वं किं वर्णयाम तव रूपमचिन्तमेतत् किं चावेषु अक्षयकारि गौरी किं चावेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणाधिकेषु हे दोषमर्थ जगतां त्रिगुणाभिदोषैर् नाज्ञायसे हरिहरादिभिरभ्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतं मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी। स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुचायसे त्वमदेव जने स्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमाभ्याससे सुनियतेन्द्रियतत्त्वसारे मोक्षार्तिभिर्मुक्तिरसमस्तदोषैर् सा भगवती परमा हि देवी शब्दात्मिका यजुषा निदाना बुधगीतराम्यपदपाठवतां दसाम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गवसागर नौरसङ्गा श्रीकै। मौलिकृत प्रतिष्ठा ईषत्सहस्रकमल परिपूर्णचन्द्र विमानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रयत्नमातरुषा तथापि पात्रं विलोक्य सहिषा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मोद्याच्छशाकसदृशच्छवियन्यसत्य प्राणामुवोच महिषस्तदतीव चेन ये जीव्यते कुकृतान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सतो विनाशयसि गो भवति कुलानि यातमेतदुनैव यदस्तमेत नीताम्बलं सुविपुलं महिषासुरस्य ते सम्मना जनपदेषु दलानि तेषां तेषां यशांसि न जसीदति सर्ववर्गा धन्यास एव निवृत्तात्मजभृत्यतारां येषां सभाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्मा न्यायाधृता प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति जगतो भवति प्रसादात् लोकत्रयेऽपि वरदानं देवि तेन दुर्गे स्मृता हरसि भीतिमशेष जन्तो स्वर्गे स्मृता मतिमदेव शुभं ददासि दारिद्र्यदोषभयहारिणि गात्वधन्या सर्वोपकारकरणाय सदा चेता हेर्हतर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्रामभृतुमधिगम्य दिवं प्रयान्तु मा त्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानर्षु यत्प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि शस्त्रभूता एतामधिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकर स्फुरणैस्ततोकैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदचिन्तमतुल्यमन्ये वीरं निष्ठुरता च दृष्ट्वा त्वयि एव ब्राह्मणा प्रसूल शैवधरसुरेश्वरी सौम्यानि यानि रूपाणि तैलकिं चरन्ते यानि च तद्घोराणि तैलक्षा संसभवं खड्गशूलदादि कर्पल्लव संगीते रस्मान् ऋषिरुवाच एवं देवी कुसुमेन द्रवैस्याजितां धात्रिता गन्धर्वणीमणिः भक्त्या समस्ते गुरुस्तुता प्राप्रसादमुखी समस्तान् प्रदान देव्योवाच वेदान्तसा सर्वे तस्मै दिव्यांस्तं दिव्यावजू भगवत्यागतं सर्वं न किञ्चित् वशुते यदयां नेद शत्रुस्माकं महिषासुरो यच्चापि विरोधेस्यास्माकं महेश्वरी संस्मृता सर्वदा ब्राह्मणो हिंसिता परमापद यस्मृति विस्तार। कामतोषयस्ते मंगलाने तस्य विद्ये संपदामते स्मृतसन्नादं भवेदा सर्वदा काम्ये ऋषिर्वायु देवजाता जीवते चतुर्दितां प्रतिदितां कालिवान्तरितां भूमसम्पदता पुरादेवी देवदेवी चतुर्दोर्पणमस्तु विनियोगः ध्यान ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्ताभ्यै ददतीं घनान्तविलस शीतांशुतुल्यप्रभां गौरी समुद्भवां त्रिजगतां मारारभो नमः पूर्वामन्त्रसरस्वतीमनुभजे शुम्भादिदैत्यादिनी ॐ क्लीं ऋषिर्वाचुराशुं निर्माभ्यामसुराभ्यं ताभ्यं देवते कार्तेनो गवेर्यां च प्रदाते वरुणस्य च ताभ्यं प्रणतिं च कृत्वा निकं च तद्देवेन सुतवशायपराजिताः रुद्राय नमो नित्याय गौरी धात्रे नमो नमो ज्योत्स्नाचन्द्रमणि सुखसुरवा कल्याणप्रदामृते सिद्धे ब्रह्मणमचेन्दे भगवतां ब्रह्मश्रवणे नमो नमो दयादर्भाय सरसर्कारणे ख्यातते कृष्ण धवलसमनवाति समयधरोदरतस्य नमो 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 जगदीशाय देवे कृते नमो नमः या देवी सर्वभूतेषु विष्णुमयं नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु चैतन्यं विद्यते नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लयरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु सुधारूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण सदा नमः तस्यै या देवी सर्वभूतेषु शान्तिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु दयारूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु तुलसीरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण सदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः इन्द्रियादोषादि भूतनां शङ्करेशं भूते तत्त्वं तस्यै भवति देवी नमो नमः कीर्तिरूपेण भैवतं नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः सा स्वरे पुरुषं तदा सुरेन्द्रं सेविता कृतसानसुमे दुष्टे या सावधं ज्योतिता विधैरस्मा विरजा सुरेन्द्रमस्ते या च सदाशनमेव अन्तिनाथरावदभक्तिविनम्रमूर्तिभिर्षिरुवाच एवं समाधियुक्तां देवनं पार्वती स्नातमये चारुविमर्दना सा प्रभृतां सुरां समरोवद्भिः शैर्कुशतदास्या समद्भूता भविजिवा सुधर्मये तद्गृह्यते शुभदेनाकृते सेवे समये समये निशुम्भे पराजितैः शरीरकोशादस्याः पार्वत्यार्चनाम्बिका तस्यां प्रविदं तु कृष्णपुत्रापि पार्वती कलिकितमाख्यातमसलिकदासं परमब्रह्मविनाशमनोहरं तथा चण्डमुण्डस्य प्रत्यक्षं शुभाचाख्यातज्योतिषमनोहरं महाचमाचलं नैव देशं चित्तमदाताभिषेकमति चारमयि यानि रत्नानि छादयामास जङ्ग्रे च मुण्डशिते सहस्रश तानि भस्मानित्यर्मुखं भौर्यदार्गबिम्बानि शुभानि उदाजमासिमहं दृष्ट्वा चण्डं निपातितं च विस्मादिजयात्रा तिरचाण्डस्य गलिचकृत्वा कुटुम्बजवरवचनासमिश्रमेतचण्डिकामायतवधृतचण्डकुटवासवसु युद्धे केशं शोषोजानिशिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डो महासुरो उवाच काले ललितं चण्डिकावचः तस्मात् चण्डं च मुण्डं च गृहीत्वा तं जागृतामृते लोके ख्यातते विशति। ॐ श्रीमार्कण्डश्रावणिगुणदेवी महात्मे चण्डमुण्डमोत्सव नाम श्रीदुर्गार्पणमस्तु। ध्यानं ॐ अरुणां करुणातराङ्गिताक्षी धृतपाशाङ्कुश बाणचापहस्तां अणिमादिभिरावृतामयूखै रहमे देव विभवैव। ॐ भीषणकाले ध्यानमन्धकञ्जनिमरुचिराजमा। वरमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र वरदाम्बिकेशमनिशं मधुराश्रयामि। राजवाचम् तदा सिंहो मानव तेजरे महामदेव देव गाम देव दिशो दिशो कर समर्थ कर क्षमा कर देव कर देव रोहिता 18 तिष्ठेति व्याजार रुचिराम्रविचन्द्रवहने नेतां धनुशरयुताङ्कुशपाशशूलम् निर्भुजैः ददति शिवशक्तिरूपां कामेश्वरीं हृदि भजामि हृदयेन्दुलेखाम्। सर्वलोकभयङ्करं बालरविद्युते बिन्दु किरीटां तुङ्गकुचानयनत्रययुक्तां स्मेरमोघिं वरदाङ्गुशपाशां भेदिकरां प्रभजे भुवनेशि। ॐ शीर्वजं देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावनि पुरोगमास्तां कात्यायनीं दुष्टो भूरिष्ठलाभान् विकाशे वक्त्राब्ज विकाशिताशा देवी प्रपन्नाति हरे प्रसीदा प्रसीदा मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरि देवी चराचरस्य आधारभूता जगतस्त्वमेका महेश्वरूपेण यतस्थितासि अपां स्वरूपास्थित्या त्वयैतं दाप्यायते कृत्स्नमलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया समोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्ता समदेवी वेदा स्त्रिया समस्ता सकला जगत्सु त्वयैकया पुरे बम्बयैतं काते स्तोते सर्वदा देवी सर्वदा देवी नारायण नमस्ते नारायणी नमस्ते शांगगृहीत वर्मा युधे नमस्ते वैष्णवी रूपे नारायणी नमस्ते गृहीत वर्मा त्रैलोक्य नारायणी नमस्ते किरीटिने महाबलसहस्रणे नोजले चित्प्राणे चंद्रे नारायण नमस्ते शिवदूती स्वरूपेण हदते ते महाबले गुरुवे महारावे नारायण नमस्ते नारायणी नमोस्ते लक्ष्मी महाविजय महारात्रि महाविजय नारायण नमोस्ते भूति भारतमसि नियते प्रसीदे जय नारायणी नमस्ते सर्वे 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 समन्विते व्यवसायिनो देवी दुर्गे देवी नमस्ते देवतम समेलो चंद्र भूषण पात्र सर्वे देवकते नमस्ते ज्वराकर मंत्र शेष सुसर दुष्ण भेते भद्रकाली नमस्ते यजते तेजं सूर्य नमः यजते साखंडा पादनो देवा विवंदने असुर श्री वसा पंचरस्ते सकल सुर खड्ग वातो चंडिके दान्ताभ्य रोगन पहंसि दुष्टा रुष्टा तु कामान सकलान विष्टान् त्वामाश्रितान विपन्नराणां त्वामाश्रिताय शरणं प्रयन्ति एतत्कृतं यत्कथनं त्वया धर्मद्विषां देवी महासुराणां रूपैरनेके करोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च कात्वधन्या ममत्वगर्ते महान्यकारे विभ्रमयन्ते तदतीव विश्वं रक्षांसि यत्रोग ईशा जनगा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तत्रादि मध्ये तत्र स्थितं परिपासि विश्वं विश्वेश्वरी परिपासि विश्वं विश्वात्मिका धारयसि ते विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्ति नम्रा देवी प्रसीद परिपालनो निवेदनितं सर्वदा सुतनीं। श्री गणपते जयते। ओम आश्रयमाणमन्त्रब्रह्मशरुद्राशय महालक्ष्मी देवतां बीजं ह्रीं शक्ति क्लीं कीलकं श्री महाकाली महालक्ष्मी सरस्वती प्रजापति विनियोग ब्रह्म विष्णु नमः शिरसि गायत्री श्रीकरश्वचन्द्रमुखे महाकाली मातृ देवतानदी ऐं बीजानम गुह्य ह्रीं शक्ति नमः पादयोः क्लीं कर्मनाभ ऐं चामुण्डा च ओम ऐं करन्यास ओम ऐं अंगुष्ठाभ्यां नमः। ओम ह्रीं दर्शनीभ्यां क्लीं मतिमां चामुण्डानां ज्ञान ओम ऐं ह्रीं जय श्री क्लीं चामुण्डा कवचाय ओम जय श्री चामुण्डा विजय स्थापकं शिखाय क्लीं रावण जागरण ओम गुणवा गणे दक्षिणां ओम ऐं प्राची नमः ओम ऐं गणपतये नमः दक्षिणाय नमः गणपतये नमः गणपतये नमः क्लीं वायुवे चामुण्डाय नमः ओम चामुण्डाय षड् नमः चामुण्डाय विजय चामुण्डाय विजय भूमिये नमः। ध्यानं खड्गं जागृतेषु चापपरिहां शूलं भुषुण्डिं शिरा शङ्खं ददतीं करैस्त्रिनयनां सर्वाङ्गभूषामृतां नीलास्मद्युतिमासपाददशकां सेवे महाकालिकां रामास्त्वपिदेहलौ कमलजो हन्तो मधो कैटभम् अक्षास्त्रकरशुङ्गदेषु कुलिशां पद्मं धनुष्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजं घण्टां सुराजनं शूलं पाशसुदर्शने च ददति हस्ते प्रसन्नाननां सेवे सैर्वमन्त्रिणीमिमः लक्ष्मीं सरोजस्थितां घण्टाशूललानि शङ्खमुसले चक्रं धनुसायकं हस्ताब्जै ददतीं घनान्तविलस शीतां चतुर्यप्रभां गौरी देहसमुद्भवां जगता माधारभूतां महा पूर्वा मातृ सरस्वती मनुभजे शुम्भादिदैत्यनाथे। ओम ऐं ह्रीं लक्ष्मालिकाय नमः महामाले महामाय सर्वशक्ति स्वरूपिणे चतुर्वर्गेश्वरस्नानमर्जदाव ओम अविनं कुरु मालितं गणामि शङ्करजवसिद्धवसीदवंशिते ओम अक्षमालविशुद्धिं देहि समर्थ साधिनी साधये सर्वशक्ति परिकल्प परिकल्पय मे स्वाहा। ओम।